सर्वेभ्यो नमो नमः। आज हम सभी लोग लघु सिद्धांत कौमुदी के पंच संधि का उच्चारण करने जा रहे हैं। नत्वा सरस्वतीं देवीं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। शुद्धां गुण्यां करोम्यहम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। पाणिनीय प्रवेशाय पाणिनीयप्रवेशाय लघु सिद्धांत कौमुदी। लघुसिद्धान्तकौमुदीं। पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदी। पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अथ संज्ञा प्रकरणम्। अथ संज्ञाप्रकरणम्। अयुड अयुड ऋलृक ऋलृक एयोंग एयोङ् अयौच अयौच हयवरट हयवरट् लड़ लड यमगणनम यमगणनम् झभै झभै घट धश घडधस जबगड दश जबगडदस खफ छठथ चटतौ कफ चटत चटतौ कपय कपय शशसर सससर हल हल इति इति माहेश्वराणि माहेश्वराणि सूत्राणादि सूत्राण्यादि संज्ञार्थानि। संज्ञार्थानि। इति माहेश्वराणि सूत्राणादि संज्ञार्थानि। इति माहेश्वराणि सूत्राण्यादि संज्ञार्थानि। एषामन्त्या येषामन्त्या इतः। इतः। एषामन्त्या इतः। येषामन्त्या इतः। हकारादिष्वकार हकारादिस्वकार उच्चारणार्थः। उच्चारणार्थः। हकारादिष्वकार उच्चारणार्थः। हकारादिस्वकार उच्चारणार्थः। लण् मध्ये गणमध्ये त्वित्संज्ञकः। त्वित्संज्ञकः। लण् मध्ये त्वित्संज्ञकः। गणमध्ये त्वित्संज्ञकः। हलन्त्यम्। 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 उपदेशे अन्त्यम्। उपदेशे अन्त्यम्। हलित् स्यात्। हलित् स्यात्। उपदेशेऽन्त्यं हलित् स्यात्। उपदेशेऽन्त्यं हलित् स्यात्। उपदेश उपदेश आद्योच्चारणम्। आद्योच्चारणम्। उपदेश आद्योच्चारणम्। उपदेश आद्योच्चारणम्। सूत्रेष्वदृष्टं सूत्रेष्वदृष्टं पदं पदं सूत्रान्तराद् सूत्रान्तरात् दनुवर्तनीयं अनुवर्तनीयं सर्वत्र। सर्वत्र। सूत्रेष्वदृष्टं पदं सूत्रान्तरादनुवर्तनीयं सर्वत्र। सूत्रेष्वदृष्टं पदं सूत्रान्तरादनुवर्तनीयं सर्वत्र। अदर्शनं लोपः। अदर्शनं लोपः। अदर्शनं लोपः। अदर्शनं लोपः। प्रसक्तस्यादर्शनं प्रसक्तस्यादर्शनं लोपसंज्ञं लोपसंज्ञं स्यात्। स्यात्। प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात्। प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात्। तस्य लोपः। तस्य लोपः। तस्येतो तस्येतो लोपः स्यात्। लोपः स्यात्। तस्येतो लोपः स्यात्। तस्येतो लोपः स्यात्। णादयो णादयो णाद्यर्थाः। णाद्यर्थाः। णादयो णाद्यर्थाः। णादयो णाद्यर्थाः। आदिरन्त्येन सहेता। आदिरन्त्येन सहेता। आदिरन्त्येन सहेता। आदिरन्त्येन सहेता। अन्त्येनेता अन्त्येनेता सहित सहित आदिर्मध्यगानां आदिर्मध्यगानां स्वस्य च स्वस्य च संज्ञा स्यात्। संज्ञा स्यात्। यथाडिति यथाडिति आ इ उ वर्णानां आ इ उ वर्णानां संज्ञा। संज्ञा। अन्त्येनेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा स्यात्। यथाडिति आ इ उ वर्णानां संज्ञा। अन्त्येनेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा स्यात्। यथाडिति आ इ उ वर्णानां संज्ञा। एवं एवं अच हल अच हल अलित्यादयः। अलित्यादयः। एवमच हल अलित्यादयः। एवमच हल अलित्यादयः। ऊकालो ऊकालो ह्रस्व दीर्घ प्लुतः। ह्रस्व दीर्घ प्लुतः। ऊकालो ह्रस्व दीर्घ प्लुतः। ऊकालो ह्रस्व दीर्घ प्लुतः। उश्च ऊश्च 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 वः। वः। उश्च ऊश्च ऊश्च वः। उश्च ऊश्च ऊश्च वः। वाम वाम काल इव काल इव कालो कालो यस्य यस्य सोच सोच क्रमात् क्रमात् ह्रस्व दीर्घ प्लुत संज्ञः ह्रस्व दीर्घ प्लुत संज्ञः स्यात्। स्यात्। वाम काल इव कालो यस्य सोच क्रमात् ह्रस्व दीर्घ प्लुत संज्ञः स्यात्। वाम कालो इव कालो यस्य सोच क्रमात् ह्रस्व दीर्घ प्लुत संज्ञः स्यात्। सा प्रत्येक प्रत्येक मुदात्तादिभेदेन मुदात्तादिभेदेन त्रिधा। त्रिधा। सा प्रत्येक मुदात्तादिभेदेन त्रिधा। सा प्रत्येक मुदात्तादिभेदेन त्रिधा। उच्चैरुदात्तः। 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 नीचैरनुदात्तः। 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 समाहारः। समाहारः। स्वरितः। स्वरितः। समाहारः स्वरितः। समाहारः स्वरितः। स। स। नवविधोऽपि। नवविधोऽपि। प्रत्येक। प्रत्येक। मनुनासिकत्वा। मनुनासिकत्वा। ननुनासिकत्वाभ्यां। अनुनासिकत्वाभ्यां। द्विधा। द्विधा। स नवविधोऽपि। सा नवविधोऽपि। प्रत्येक मनुनासिकत्वा ननुनासिकत्वाभ्यां द्विधा। प्रत्येक मनुनासिकत्वा ननुनासिकत्वाभ्यां द्विधा। मुखनासिका। मुखनासिका। वचनोऽनुनासिकः। वचनोनुनासिकः। मुखनासिका वचनोऽनुनासिकः। मुखनासिका वचनोनुनासिकः। मुख सहित। मुख सहित। नासिक। नासिक। योच्चार्यमाणो। योश्चारमाणो। वर्णो। वर्णो। नुनासिक संज्ञः स्यात्। नुनासिक संज्ञा स्यात्। मुख सहित नासिक योच्चार्यमाणो वर्णोऽनुनासिक संज्ञः स्यात्। मुख सहित नासिकयोच्चार्यमाणो वर्णोनुनासिक संज्ञा स्यात्। तदित्थम्। तदित्थम्। आ इ उ ऋ। आ इ उ ऋ। एषां। येषां। वर्णानां। वर्णानां। प्रत्येक। प्रत्येक। अष्टादश। 18 भेदाः। भेदाः। तदित्थम् आ इ उ ऋ एषां वर्णानां प्रत्येकमष्टादश भेदाः। तदित्थम् आ इ उ ऋ येषां वर्णानां प्रत्येकमष्टादश भेदाः। लृवर्णस्य। त्रिवर्णस्य। 12। 12। तस्य। तस्य। दीर्घाभावात्। दीर्घाभावात्। लृवर्णस्य 12 तस्य दीर्घाभावात्। त्रिवर्णस्य 12 तस्य दीर्घाभावात्। एचामपि। एतामपि। 12। 12। तेषां। तेषां। ह्रस्वाभावात्। ह्रस्वाभावात्। एचामपि 12 तेषां ह्रस्वाभावात्। एचामपि 12 तेषां ह्रस्वाभावात्। तुल्यास्य प्रयत्नं सवर्णम्। तुल्यास्य प्रयत्नं सवर्णम्। तुल्यास्य प्रयत्नं सवर्णम्। तुल्यास्य प्रयत्नं सवर्णम्। ताल्वादि। ताल्वादि। स्थानम्। स्थानम्। आभ्यन्तर। आभ्यन्तर। प्रयत्नस्। प्रयत्नस्। चेत्ये। चेत्ये। तद्वयम्। तद्वयम्। यस्य येन। यस्य येन। तुल्यं। तुल्यं। तन्मिथः। तन्मिथः। सवर्णसंज्ञं। सवर्णसंज्ञं। स्यात्। स्यात्। ताल्वादिस्थानमाभ्यन्तर प्रयत्नश्चेत्येतद्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात्। ताल्वादि स्थानमाभ्यन्तर प्रयत्नश्चेत्येतद्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात्। रील् रि। रील् रि। वर्णयोर्मिथः। वर्णयोर्मिथः। सावर्ण्यं। सावर्ण्यं। वाच्यं। वाच्यं। रील् रि वर्णयोर्मिथः सावर्ण्यं वाच्यं। रील् रि वर्णयोर्मिथः सावर्ण्यं वाच्यम्। अकुह विसर्जनीयानां कण्ठः। अकुह विसर्जनीयानां कण्ठः। इचुयशानां तालु। इचुयसानां तालु। ऋटुरसाणां मूर्धा। ऋतुरसाणां मूर्धा। ऋतुलसानां दन्ताः। ऋतुलसानां दन्ताः। उपूपधमानीयानामोष्ठौ। उपूपद्मानीयानामोष्ठौ। उपूपधमानीयानामोष्ठौ। उपूपद्मानीयानामोष्ठौ। यमगणनानां। यमगणनानां। नासिका च। नासिका च। एदैतोः। एदैतोः। कण्ठतालु। कण्ठतालु। ओदौतोः। ओदौतोः। कण्ठोष्ठं। कण्ठोष्ठं। वकारस्य। वकारस्य। दन्तोष्ठं। दन्तोष्ठं। जिह्वामूलीयस्य। जिह्वामूल्यस्य। जिह्वामूलम्। जिह्वामूलम्। जिह्वामूलीयस्य जिह्वामूलम्। जिह्वामूल्यस्य जिह्वामूलम्। नासिकानुस्वारस्य। नासिकानुस्वारस्य। यत्नो द्विधा। यत्नो द्विधा। आभ्यन्तरो। आभ्यन्तरो। बाह्यश्च। बाह्यश्च। आद्यः। आद्यः। पञ्चधा। पञ्चधा। स्पृष्टे। स्पृष्टे। सत्स्पृष्टे। सत्स्पृष्टे। तद्विवृत्। विवृत्। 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 संवृत्। संवृत्। भेदात्। भेदात्। आद्यः पञ्चधा। आद्यः पञ्चधा। स्पृष्टे सत्स्पृष्टे सद्विवृत् विवृत् संवृत् भेदात्। स्पृष्टे सत् स्पृष्टे सत् विवृत् विवृत् संवृत् भेदात्। तत्र। तत्र। स्पृष्टं। स्पृष्टं। प्रयत्नं। प्रयत्नं। स्पर्शानां। स्पर्शानां। तत्र स्पृष्टं प्रयत्नं स्पर्शानां। तत्र स्पृष्टं प्रयत्नं स्पर्शानां। ईषत् स्पृष्टम् अन्तःस्थानाम्। ईषत् स्पृष्ट अन्तःस्थानाम्। ईषत् स्पृष्टमन्तःस्थानाम्। ईषत् स्पृष्टमन्तःस्थानाम्। ईषद् विवृतम् ऊष्मणाम्। ईषद् विवृतम् ऊष्मणाम्। विवृतम्। विवृतम्। स्वराणाम्। स्वराणाम्। ह्रस्वस्य। ह्रस्वस्य। अवर्णस्य। वर्णस्य। संयोगे। संयोगे। संवृतम्। संवृतम्। ह्रस्वस्यावर्णस्य। ह्रस्वस्य वर्णस्य। प्रयोगे संवृतम्। प्रयोगे संवृतम्। प्रक्रियादशायां। प्रक्रियादशायां। तु विवृतमेव तु विवृतमेव बाह्य बाह्य प्रयत्नस्त्वे प्रश्नस्त्वे एकादशधा एकादशधा बाह्य प्रयत्नस्त्वेकादशधा बाह्य प्रयत्नस्त्वेकादशधा विवारः विवारः संवारः संवारः श्वासो श्वासो नादो नादो घोषो घोषो अघोषो अघोषो अल्पप्राणो अल्पप्राणो महाप्राण महाप्राण उदात्तोऽनुदात्तः तोर्णात्तः स्वरितश्चेति स्वरितश्चेति विवारः संवारः श्वासो नादो घोषो अघोषो अल्पप्राणो महाप्राण उदात्तोऽनुदात्तः स्वरितश्चेति विवारः संवारः श्वासो नादो घोषो अघोषो अल्पप्राणो महाप्राण उदात्तोऽनुदात्तः स्वरितश्चेति खरो खरो विवाराः विवारः श्वासा श्वासा अघोषाश्च अघोषाश्च खरो विवाराः श्वासा अघोषाश्च खरो विवारः श्वासा अघोषाश्च हसः हसः संवारा संवारा नादा नादा घोषाश्च घोषाश्च हसः संवारा नादा घोषाश्च हस संवारा नादा घोषाश्च वर्गाणां वर्गाणां प्रथम प्रथम तृतीय तृतीय पञ्चमा पञ्चमा यडस् यणस् चाल्पप्राणाः चाल्पप्राणाः वर्गाणां प्रथम तृतीय पञ्चमा यडश्चाल्पप्राणाः वर्गाणां तृतीय वर्गाणां प्रथम तृतीय पञ्चमा यडश्चाल्पप्राणाः वर्गाणां प्रथम तृतीय पञ्चमा यणश्चाल्पप्राणाः वर्गाणां वर्गाणां द्वितीय द्वितीय चतुर्थौ चतुर्थौ शलश्च शलश्च महाप्राणाः महाप्राणाः वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः कादयो कादयो मावसानाः मांसानाः स्पर्शाः स्पर्शाः कादयो मावसानाः स्पर्शाः कादयो मांसानाः स्पर्शाः यडोऽन्तस्थाः यणोऽन्तस्थाः शल ऊष्माणः शल ऊष्माणः अचः स्वराः अचः स्वराः अह का अह का अह खा अह खा इति कखाभ्यां इति कखाभ्यां प्रागर्ध प्रागर्ध विसर्ग विसर्ग सदृशो सदृशो जिह्वामूलीयः जिह्वामूलीयः अह का अह खा इति कखाभ्यां प्रागर्ध विसर्ग सदृशो जिह्वामूलीयः अह का अह खा इति प्रागर्ध विसर्ग सदृशो जिह्वामूलीयः अह प अह प अह फ अह फ इति पफाभ्यां इति पफाभ्यां प्रागर्ध प्रागर्ध विसर्ग विसर्ग सदृश सदृश उपधमानीयः पदमानीयः अह प अह फ इति पफाभ्यां प्रागर्ध विसर्ग सदृश उपधमानीयः अह प अह फ इति पफाभ्यां प्रागर्ध विसर्ग सदृश उपदमानीयः अंग अह अङ् अह इत्यचः इत्यचः परावनुस्वार परावनुस्वार विसर्गौ विसर्गौ अंग अह इत्यचः परावनुस्वार विसर्गौ अङ् अह इत्यचः परावनुस्वार विसर्गौ अणुदित् अणुदित् सवर्णस्य सवर्णस्य च प्रत्ययः च प्रत्ययः अणुदित् सवर्णस्य च प्रत्ययः अणुदित् सवर्णस्य च प्रत्ययः प्रतीयते प्रतीयते विधीयत विधीयत इति प्रत्ययः इति प्रत्ययः प्रतीयते विधीयत इति प्रत्ययः प्रतीयते विधीयत इति प्रत्ययः अविधीयमानो अविधीयमानो अणुदिच्च अणुदिच्च सवर्णस्य सवर्णस्य संज्ञा स्यात् संज्ञा स्यात् अविधीयमानोऽणुदिच्च सवर्णस्य संज्ञा स्यात् अवधीयमानो अणुदिच्च सवर्णस्य संज्ञा स्यात् अत्रैवाण् अत्रैवाण् परेण परेण णकारेण णकारेण अत्रैवाण् परेण णकारेण अत्रैवाण् परेण णकारेण कुचु टु तु पु ऊचु टु पु पु एते उदितः एते उदितः तदेवम् तदेवम् अ अ इत्यष्टादशानां संज्ञा इत्यष्टादशानां संज्ञा तथेकारोकारौ अथेकारोकारौ ऋकारस्त्रिंशतः ऋकारस्त्रिंशतः एवं एवं ऋकारोऽपि ऋकारोऽपि एचो द्वादशानाम् एचो द्वादशानाम् अनुनासिका अनुनासिका ननुनासिकभेदेन ननुनासिकभेदेन यवला यवला द्विधा द्विधा अनुनासिका ननुनासिकभेदेन यवला द्विधा अनुनासिका ननुनासिकभेदेन यवला द्विधा तेन तेन ननुनासिकास्ते ननुनासिकास्ते द्वयोर् द्वयोर् द्वयोः संज्ञा द्वयोः संज्ञा तेन ननुनासिकास्ते द्वयोर् द्वयोः संज्ञा तेन ननुनासिकास्ते द्वयोर् द्वयोः संज्ञाः। परः परः सन्निकर्षः सन्निकर्षः संहिता। संहिता। परः सन्निकर्षः संहिता। परः सन्निकर्षः संहिता। वर्णानामति वर्णानामति सहितः सहितः सन्निधिः सन्निधि संहिता संज्ञः संहिता संज्ञः स्यात्। स्यात्। वर्णानामति सहितः सन्निधिः संहिता संज्ञः स्यात्। वर्णानामति सहितः सन्निधि संहिता संज्ञः स्यात्। हलोऽनन्तराः संयोगः। हलोऽनन्तराः संयोगः। हलोऽनन्तराः संयोगः। हलोऽनन्तराः संयोगः। अजभिरव्यवहिता अजभिर्व्यवहिता हलः हलः संयोग संज्ञाः संयोगसंज्ञाः स्युः। स्युः। अजभिरव्यवहिता हलः संयोग संज्ञाः स्युः। अजभिरव्यवहिता हलः संयोग संज्ञाः स्युः। सुप्तिगन्तं पदम्। सुप्तिगन्तं पदम्। सुप्तिगन्तं पदम्। सुप्तिगन्तं पदम्। सुबन्तं सुबन्तं तिगन्तं तिगन्तं च च पदसंज्ञं स्यात्। पदसंज्ञं स्यात्। सुबन्तं तिगन्तं च पदसंज्ञं स्यात्। सुबन्तं तिगन्तं च पदसंज्ञं स्यात्। इति संज्ञा प्रकरणम्। इति संज्ञाप्रकरणम्। अथात् संधि। अर्थात् संधि। इको इको यडचि। यडचि। इको यडचि। इको यडचि। इकः स्थाने इकः स्थाने यड स्यादचि। यड स्यादचि। यड स्यादचि। संहितायां विषये। संहितायां विषये। इकः स्थाने यड स्यादचि संहितायां विषये। इकः स्थाने यड स्यादचि संहितायां विषये। सुधि उपास्य सुधि उपास्य इति स्थिते। इति स्थिते। सुधि उपास्य इति स्थिते। सुधि उपास्य इति स्थिते। तस्मिन्निति तस्मिन्निति निर्दिष्टे निर्दिष्टे पूर्वस्य। पूर्वस्य। तस्मिन्निति निर्दिष्टे पूर्वस्य। तस्मिन्निति निर्दिष्टे पूर्वस्य। सप्तमी सप्तमी निर्देशेन निर्देशेन विधीयमानं विधीयमानं कार्यं कार्यं वर्णान्तरेण वर्णान्तरेण अव्यवहितस्य अव्यवहितस्य पूर्वस्य पूर्वस्य बोध्यं बोध्यं निर्देशेन निर्देशेन विधीयमानं विधीयमानं कार्यं कार्यं वर्णान्तरेण वर्णान्तरेण व्यवहितस्य व्यवहितस्य पूर्वस्य पूर्वस्य बोध्यं। बोध्यं। सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण व्यवहितस्य पूर्वस्य बोध्यं। सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण व्यवहितस्य पूर्वस्य बोध्यं। स्थानेन्तरतमः। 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 प्रसंगे सति। प्रसंगे सति। सदृशतम। सदृशतम। आदेशः। आदेशः। स्यात्। स्यात्। प्रसंगे सति सदृशतम आदेशः स्यात्। प्रसंगे सति सदृशतम आदेशः स्यात्। सुधाय। सुधाय। उपास्य। उपास्य। इति जाते। इति जाते। सुधाय उपास्य इति जाते। सुधाय उपास्य इति जाते। अनचि च। अनचि च। अनचि च। अनचि च। अचः परस्य। अचः परस्य। यरो द्वे वा। यरो द्वे वा। स्तो न त्वचि। स्तो न त्वचि। अचः परस्य यरो द्वे वा स्तो न त्वचि। अचः परस्य यरो द्वे वा स्तो न त्वचि। इति धकारस्य। इति धकारस्य। द्वित्वेन। द्वित्वेन। सुधाधाय। सुधाधाय। उपास्य। उपास्य। इति जाते। इति जाते। इति धकारस्य द्वित्वेन सुधाधाय उपास्य इति जाते। इति धकारस्य द्वित्वेन सुधाधाय उपास्य इति जाते। झलाम। झलाम। जश। जश। झसि। झसि। झलाम जश झसि। झलाम जश झसि। स्पष्टम्। स्पष्टम्। इति। इति। पूर्वधकारस्य। पूर्वधकारस्य। दकारः। दकारः। इति पूर्वधकारस्य दकारः। इति पूर्वधकारस्य दकारः। संयोगान्तस्य। संयोगान्तस्य। लोपः। लोपः। संयोगान्तस्य लोपः। संयोगान्तस्य लोपः। संयोगान्तं। संयोगान्तं। यत्पदं। यत्पदं। तदन्तस्य। तदन्तस्य। लोपः स्यात्। लोपः स्यात्। संयोगान्तं यत्पदं तदन्तस्य लोपः स्यात्। संयोगान्तं यत्पदं तदन्तस्य लोपः स्यात्। अलोन्त्यस्य। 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 षष्ठी। षष्ठी। निर्दिष्टो। निर्दिष्टो। त्यस्याल्। अन्तस्यात्। आदेशः स्यात्। आदेशः स्यात्। षष्ठी निर्दिष्टोऽन्त्यस्याल् आदेशः स्यात्। षष्ठी निर्दिष्टो अन्तस्यात् आदेशः स्यात्। इति। इति। यलोपे। यलोपे। प्राप्ते। प्राप्ते। इति यलोपे प्राप्ते। इति यलोपे प्राप्ते। यणः। यणः। प्रतिषेधो। प्रतिषेधो। वाच्यः। वाच्यः। यणः प्रतिषेधो वाच्यः। शुद्ध्युपास्यः। शुद्ध्युपास्यः। मध्वरिः। मध्वरिः। धात्रंसः। धात्रंसः। लाकृतिः। लाकृतिः। एचो यवायावः। एचो यवायावः। एचः क्रमादय अव आय आव एते सुरचि। एचः क्रमादय अव आय आव एते सुरचि। क्रमादय अव आय आव एते स्युरचि। यथासंख्य यथासंख्य मनुदेशः अनुदेशः समानां। समानां। यथासंख्य मनुदेशः समानां। यथासंख्यमनुदेशः समानां। समसंबन्धी संसम्बन्धि विधिर्यथा विधिर्यथा संख्यं स्यात्। संख्यं स्यात्। समसंबन्धी विधिर्यथा संख्यं स्यात्। संसम्बन्धि विधिर्यथा संख्यं स्यात्। हरये हरये विष्णवे विष्णवे नायकः नायकः पावकः पावकः वान्तो वान्तो यि प्रत्यये। प्रत्यये। वान्तो यि प्रत्यये। वान्तो य प्रत्यये। यकारादौ यकारादौ प्रत्यये। प्रत्यये। ओदौ तोरव आव एतौ। यकारादौ यकारादौ प्रत्यये परे। प्रत्यये परे। ओदौ तोरव ओदौ तोरव आव आव एतौ एतौ स्तः। स्तः। यकारादौ प्रत्यये परे ओदौ तोरव आव एतौ स्तः। यकारादौ प्रत्यये परे ओदौ तोरव आव एतौ स्तः। गव्यं गव्यं नाव्यं नाव्यं अध्व अध्व परिमाणे च। परिमाणे च। अध्व परिमाणे च। अध्व परिमाणे च। गव्यूतिः गव्यूतिः अदेङ् अदेङ् गुणः। गुणः। अदेङ् गुणः। अदेङ् गुणः। अत एङ् अत एङ् च च गुणसंज्ञः स्यात्। गुणसंज्ञः स्यात्। अत एङ् च गुणसंज्ञः स्यात्। अत एङ् च गुणसंज्ञः स्यात्। तपरस् तपरस् तत्कालस्य। तत्कालस्य। तपरस्तत्कालस्य। तपरस्तत्कालस्य। तः परो। तः परो। यस्मात्। यस्मात्। स च। स च। तात्परस्। तात्परस्। चोच्चार्यमाण। चार्यमाण। समकालस्यैव। समकालस्यैव। संज्ञा स्यात्। संज्ञा स्यात्। तः परो यस्मात् स च तात्परश्चोच्चार्यमाण समकालस्यैव संज्ञा स्यात्। तः परो यस्मात् स च तात्परश्चोच्चार्यमाण समकालस्यैव संज्ञा स्यात्। आद्गुणः। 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 अवर्णादचि। अवर्णादचि। परे। परे। पूर्व। पूर्व। परयोरेको। परयोरेको। गुण। गुण। आदेशः स्यात्। आदेशः स्यात्। अवर्णादचि परे पूर्व परयोरेको गुण आदेशः स्यात्। अवर्णादचि परे पूर्व परयोरेको गुण आदेशः स्यात्। उपेन्द्रः। उपेन्द्रः। गङ्गोदकम्। गङ्गोदकम्। उपदेशे। उपदेशे। जनुनासिक। जनुनासिक। इत। इत। उपदेशे जनुनासिक इत। उपदेशे जनुनासिक एत। उपदेशे नुनासिको। उपदेशे नुनासिको। जित संज्ञः स्यात्। जित संज्ञा स्यात्। उपदेशे नुनासिको जित संज्ञः स्यात्। उपदेशे नुनासिको जित संज्ञा स्यात्। प्रतिज्ञा। प्रतिज्ञा। नुनासिक्याः। नुनासिक्याः। पाणिनीयाः। पाणिनीयाः। प्रतिज्ञा नुनासिक्याः पाणिनीयाः। प्रतिज्ञा नुनासिक्याः पाणिनीयाः। लड सूत्रस्थावर्णेन। सूत्रस्थावर्णेन। सहोच्चार्यमाणो। सहोच्चार्यमाणो। रेफो। रेफो। रलयोः। रलयोः। संज्ञा। संज्ञा। लड सूत्रस्थावर्णेन सहोच्चार्यमाणो रेफो रलयोः संज्ञा। सूत्रस्थावर्णेन सहोच्चार्यमाणो रेफो रलयोः संज्ञा। उरळरपरः। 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 रि इति। रीति। त्रिंशतः। त्रिंशतः। संज्ञे। संज्ञे। इत्युक्तम्। युक्तम्। रि इति त्रिंशतः संज्ञेत्युक्तम्। रि इति त्रिंशतः संज्ञेत्युक्तम्। तत्स्थाने। तत्स्थाने। Your. Your. स। रपरः। परः। सन्नेव। सन्नेव। प्रवर्तते। प्रवर्तते। तत्स्थाने your स रपरः सन्नेव प्रवर्तते। तत्स्थाने your स रपरः सन्नेव प्रवर्तते। कृष्णर्धि। कृष्णार्थे। तवल्कारः। तवल्कारः। लोपः शाकल्यस्य। लोपः साकल्यस्य। लोपः शाकल्यस्य। लोपः साकल्यस्य। अवर्णपूर्वयोः। अवर्णपूर्वयोः। पदान्तयोर्। पदान्तयोर्। यवयोर्लोपो। यवयोर्लोपो। वासि वासि परे परे अवर्ण पूर्वयोः पदान्तयोर्लोपो वासि परे अवर्ण पूर्वयोः पदान्तयोर्लोपवासि परे। पूर्वत्रा सिद्धम पूर्वत्रा सिद्धम पूर्वत्रा सिद्धम पूर्वत्रा सिद्धम सपाद सपाद सप्ताध्यायी सप्ताध्यायी प्रति प्रति त्रिपाद्य सिद्धा त्रिपाद्य सिद्धा त्रिपाद्यामपि त्रिपाद्यामपि पूर्वं प्रति परम परम शास्त्र शास्त्र मसिद्धम प्रसिद्धम सपाद सप्ताध्यायीं प्रति त्रिपाद्य सिद्धा त्रिपाद्यामपि पूर्वं प्रति परम शास्त्रमसिद्धम सप्ताध्यायी प्रति त्रिपाद्य सिद्धा त्रिपाद्यामपि पूर्वं प्रति परम शास्त्रमसिद्धम हर इहि हर इहि हर इहि हर इहि विष्ण इहि विष्ण इहि विष्णविः विष्ण इहि वृद्धिरादैच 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 आदैच आदैच वृद्धि संज्ञः स्यात् वृद्धि संज्ञा स्यात् आदैच वृद्धि संज्ञः स्यात् आदैच वृद्धि संज्ञा स्यात् वृद्धिरेचि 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 आदेचि परे आदेचि परे वृद्धिरेकादेशः वृद्धिरेकादेशः स्यात् स्यात् आदेचि परे वृद्धिरेकादेशः स्यात् आदेचि परे वृद्धिरेकादेशः स्यात् गुणापवादः गुणापवादः कृष्णैकत्वं कृष्णैकत्वं गङ्गौघः गङ्गौघः देवैश्वर्यं देवैश्वर्यं कृष्णौत्कण्ठ्यं कृष्णौत्कण्ठ्यम् एत्ये धत्यूट्सु दत्यूत्सु एत्ये धत्यूट्सु एते दत्यूत्सु अवर्णा अवर्णा देजाद्यो देजाद्यो रेत्ये रेत्ये धत्यो धत्यो रूढि रूढि च च परे परे वृद्धिरेकादेशः वृत्तिरेकादेशः स्यात् स्यात् अवर्णा देजाद्यो रेत्ये धत्यो रूढि च परे वृद्धिरेकादेशः स्यात् अवर्णा देजाद्यो रेत्यो धत्यो रूढि च परे वृत्तिरेकादेशः स्यात् उपैति उपैति उपैधते उपैधते पृष्ठौहः एजाद्योः किं किम् उपेतः उपेतः मा भवान् भवान् प्रेदिधत् मा भवान् प्रेदिधत् मा भवान् प्रेदिधत् अक्षा दोहिन्या रोहिण्या मुप मुप संख्यानम् संख्यानम् अक्षादोहिन्या मुपसंख्यानम् अक्षादुहिन्यां संख्यानम् अक्षौहिणी अक्षौहिणी सेना सेना अक्षौहिणी सेना अक्षौहिणी सेना प्रा प्रा दूहो दूहो ढोढ्ये ढोढ्ये शैष्येषु शैष्येषु प्रादूहो ढोढ्ये शैष्येषु प्रादूहो ढोढ्ये शैष्येषु प्रौहः प्रौढः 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 प्रौढिः प्रौढिः प्रैषः प्रैष्यः ऋते च तृतीया समासे तृतीया समासे ऋते च तृतीया समासे ऋते च तृतीया समासे सुखेन ऋतः केन ऋतः सुखार्तः सुखार्थः तृतीयेति किम् तृतीयेति किम् परमर्तः परमर्थः प्रवत् सतर कम्बल कम्बल वसनार्ण दशा नामृणे प्रवत्सतर कम्बल वसनार्ण दशा नामृणे प्रवत्सतर कम्बल वसनाल दशानामृणे प्रारणं प्राणं वत्सतरार्णम् वत्सतराणम् इत्यादि इत्यादि उपसर्गाः सर्गाः क्रियायोगे क्रियायोगे उपसर्गाः क्रियायोगे उपसर्गाः क्रियायोगे प्रादयः प्रादयः क्रियायोगे क्रियायोगे उपसर्गसंज्ञाः उपसर्गसंज्ञा स्युः स्युः। प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः प्रादयः क्रियायोगे उपसर्गसंज्ञा स्युः प्र प्र परा परा अप अप सम सम अनु अनु अव निस् निस् निर दुर् दुस् दुर् वि आंग आङ् नि नि अधि अधि अपि अपि अति अति सु सु उत् उत् अभि अभि प्रति परि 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 उप उप एते एते प्रादयः प्रादयः भूवादयो भूवादयो धातवः धातवः भूवादयो धातवः भूवादयो धातवः क्रियावाचिनो क्रियावाचिनो भ्वादयो भ्वादयो धातुसंज्ञाः स्युः धातुसंज्ञाः स्युः क्रियावाचिनो भ्वादयो धातुसंज्ञाः स्युः क्रियावाचिनो भ्वादयो धातुसंज्ञाः स्युः उपसर्गा धृति धृति धातौ धातौ उपसर्गा धृति धातौ उपसर्गा धृति धातौ। अवर्णान्ता अवर्णान्ता दुपसर्गा दुपसर्गा त्रिकारादौ त्रिकारादौ धातौ परे धातौ परे वृद्धिरेकादेशः स्यात्। वृत्तिरेकादेशः स्यात्। अवर्णान्ता दुपसर्गा त्रिकारादौ धातौ परे वृद्धिरेकादेशः स्यात्। अवर्णान्ता दुपसर्गा त्रिकारादौ धातौ परे वृत्तिरेकादेशः स्यात्। प्रार्थ्यति प्रार्थ्यते एङ्गि पररूपम् पररूपम् एङ्गि पररूपम् एङ्गि पररूपम् आदुप आदुप सर्गा सर्गा देङ्गादौ देङ्गादौ धातौ धातौ पररूप पररूप मेकादेशः स्यात्। मेकादेशः स्यात्। आदुपसर्गा देङ्गादौ धातौ पररूपमेकादेशः स्यात्। आदुपसर्गा देङ्गादौ धातौ परे पररूपमेकादेशः स्यात्। प्रेजते प्रेजते उपोषति उपोषति अचोन्त्यादि अचोन्त्यादि टी ति अचोन्त्यादि टी अचोन्त्यादिति अचां मध्ये अचां मध्ये योऽन्त्यः योऽन्त्यः स आदिर्यस्य आदिर्यस्य तट्टि तट्टि संज्ञं संज्ञं स्यात्। स्यात्। अचां मध्ये योऽन्त्यः स आदिर्यस्य तट्टि संज्ञं स्यात्। अचां मध्ये योऽन्त्यः स आदिर्यस्तट्टि संज्ञं स्यात्। शकन्ध्वादिषु सकन्ध्वादिषु पररूपं पररूपं वाच्यं वाच्यं सकन्ध्वादिषु पररूपं वाच्यं सकन्ध्वादिषु पररूपं वाच्यं तच्च टेः तच्च टेः शकन्धुः सकन्धुः कर्कन्धुः करकन्धुः मनीषा मनीषा आकृति आकृति गणोऽयम् गणोऽयम् आकृति गणोऽयम् आकृति गणोऽयम् मार्तण्डः मार्तण्डः ओमाङ्गोश्च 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 ओमि ओमि आङ्गि आङ्गि चात्परे चात्परे पररूपमेकादेशः स्यात्। पररूपमेकादेशः स्यात्। ओमि आङ्गि चात्परे पररूपमेकादेशः स्यात्। ओमि आङ्गि चात्परे पररूपमेकादेशः स्यात्। शिवायोम शिवायोम नमः नमः शिवायोम नमः शिवायोम नमः शिव एहि शिव एहि अन्तादिवच्च अन्तादिवच्च योय योय मेकादेशः मेकादेशः स पूर्वस्यान् पूर्वस्यान् वत्परस्यादिवत् वत्परस्यादिवत् योऽयमेकादेशः स पूर्वस्यान्तवत्परस्यादिवत् एतः स पूर्वस्यान् वत्परस्यादिवत् शिवे योऽयमेकादेशः स पूर्वस्यान्तवत्परस्यादिवत् परस्यादिवत् शिवे शिवेहि शिवेहि अकः अकः सवर्णे सवर्णे दीर्घः दीर्घः अकः सवर्णे दीर्घः अकः सवर्णे दीर्घः अकः सवर्णेचि अकः सवर्णेचि परे परे पूर्व पूर्व परयो परयो दीर्घ दीर्घ एकादेशः एकादेशः स्यात्। स्यात्। अकः सवर्णेचि परे पूर्व परयोर्दीर्घ एकादेशः स्यात्। अकः सवर्णेचि परे पूर्व परयो दीर्घ एकादेशः स्यात्। दैत्यारिः दैत्यारिः श्रीशः श्रीशः विष्णोदयः विष्णोदयः होत्रीकारः होत्रीकारः एङ्गः एङ्गः पदान्तादति पदान्तादति एङ्गः पदान्तादति एङ्गः पदान्तादति सर्वत्र विभाषा गोः एङ्गः पदान्तादति एङ्गः पदान्तादति पदान्ता पदान्ता देङ्गोति देङ्गोति परे परे पूर्वरूपमेकादेशः स्यात्। पूर्वरूपमेकादेशः स्यात्। पदान्ता देङ्गोति परे पूर्वरूपमेकादेशः स्यात्। पदान्ता देङ्गोति परे पूर्वरूपमेकादेशः स्यात्। हरेव हरेव विष्णोव विष्णोव सर्वत्र सर्वत्र विभाषा विभाषा गो गो सर्वत्र विभाषा गो सर्वत्र विभाषा गो लोके लोके वेदे वेदे चैङ्गन्तस्य चैङ्गन्तस्य गोरति वा प्रकृतिभावः प्रकृतिभावः पदान्ते पदान्ते लोके वेदे चैङ्गन्तस्य गोरति वा प्रकृतिभावः पदान्ते लोके वेदे चैङ्गन्तस्य गोरति वा प्रकृतिभावः पदान्ते गो अग्रम गोअग्रम गोग्रम गोग्रम एङ्गन्तस्य किम् एङ्गन्तस्य किम् चित्रग्वग्रम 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 पदान्ते किम् पदान्ते किम् गोः गो अनेकाल अनेकाल षित् सर्वस्य चित् सर्वस्य अनेकाल षित् सर्वस्य अनेकाल चित् सर्वस्य इति प्राप्ते इति प्राप्ते गिच्च गिच्च गिदने गिदने कालप कालप प्यन्तस्यैव तस्यैव स्यात् स्यात्। गिदने कालप्यन्तस्यैव स्यात्। गिदने कालप्यन्तस्यैव स्यात्। अवङ् अवङ् स्फोटायनस्य। स्फोटायनस्य। अवङ् स्फोटायनस्य। अवङ् स्फोटायनस्य। पदान्ते। पदान्ते। एङन्तस्य। एगन्तस्य। गोर्वङ्। गोर्वङ्। वाचि। वाचि। पदान्ते एङन्तस्य गोरवङ् वाचि। पदान्ते एगन्तस्य गोर्वङ् वाचि। गवाग्रं। गवाग्रं। गोग्रं। गोग्रं। पदान्ते किम्? पदान्ते किम्? गवि। गिवि। इन्द्रे च। इन्द्रे च। इन्द्रे च। इन्द्रे च। गोर्वङ्। गोर्वङ्। स्यादिन्द्रे। स्यादिन्द्रे। गोर्वङ् स्यादिन्द्रे। गोर्वङ् स्यादिन्द्रे। गवेन्द्रः। गवेन्द्रः। दूराद्धूते च। दूराद्धूते च। दूराद्धूते च। दूराद्धूते च। दूरात् सम्बोधने। दूरात् सम्बोधने। वाक्यस्य। वाक्यस्य। टेः। टेः। प्लुतो वा। प्लुतो वा। दूरात् सम्बोधने वाक्यस्य टेः प्लुतो वा। दूरात् सम्बोधने वाक्यस्य टेः प्लुतो वा। प्लुत। प्लुत। प्रगृह्य। प्रगृह्य। अचि। अचि। नित्यं। नित्यं। प्लुत प्रगृह्य अचि नित्यं। प्लुत प्रगृह्य अचि नित्यं। एतेचि। एतेचि। प्रकृत्या। प्रकृत्या। स्युः। स्युः। एतेचि प्रकृत्या स्युः। एतेचि प्रकृत्या स्युः। आगच्छ। आगच्छ। कृष्णा। कृष्ण। अत्र गौश्चरति। अत्र गौश्चरति। ईदु। इदु। दे। द्विवचनं। द्विवचनं। प्रगृह्यम्। प्रगृह्यम्। ईदु दे द्विवचनं प्रगृह्यम्। इदु दे द्विवचनं प्रगृह्यम्। ईदु दे दन्तं। इदु दे दन्तं। द्विवचनं। द्विवचनं। प्रगृह्यं। प्रगृह्यं। स्यात्। स्यात्। ईदु दे दन्तं द्विवचनं प्रगृह्यं स्यात्। इदु दे द्विवचनं स्यात्। हरि एतौ। हरि एतौ। विष्णु इमौ। विष्णु इमौ। गंगे अमु। गंगे अमु। अदसो। अदसो। मात्। मात्। अदसो मात्। अदसो मात्। अस्मात्। अस्मात्। परा। परा। विदूतौ। विदूतौ। प्रगृह्यौ। प्रगृह्यौ। स्तः। स्तः। अस्मात् परा विदूतौ प्रगृह्यौ स्तः। अस्मात् परा विदूतौ प्रगृह्यौ स्तः। अमी ईशा। अमी ईशा। राम। राम। कृष्णावमु। कृष्णावमु। आसाते। आसाते। राम कृष्णावमु आसाते। राम कृष्णावमु आसाते। मात् किं। मात् किम्। अमुकेत्र। अमुकेत्र। चादयो सत्त्वे। चादयो सत्त्वे। चादयो सत्त्वे। चादयो सत्त्वे। अद्र। अद्र। व्यार्थास्। व्यार्थास्। चादयो। चादयो। निपाताः। निपाताः। स्युः। स्युः। अद्रव्यार्थाश्चादयो निपाताः स्युः। अद्रव्यार्थाश्चादयो निपाताः स्युः। प्रादयः। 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 एतेऽपि तथा। एतेऽपि तथा। एतेऽपि तथा। एतेऽपि तथा। निपात। निपात। एका जनांग। एका जनांग। निपात एका जनांग। निपात एका जनांग। एकोज। एकोज। निपात। निपात। आङ्वर्जः। आङ्वर्जः। प्रगृह्यः। प्रगृह्यः। स्यात्। स्यात्। एकोज निपात आङ्वर्जः प्रगृह्यः स्यात्। एकोज निपात आङ्वर्जः प्रगृह्यः स्यात्। इ इन्द्रः। इ इन्द्रः। उ उमेशः। उ उमेशः। वाक्य स्मरण। वाक्य स्मरण। योरगित। योरगित। वाक्य स्मरण योरङ्गित। वाक्य स्मरण योरङ्गित। आ एवं नुमन्यसे। आ एवं नुमन्यसे। आ एवं किल तत्। आ एवं किल तत्। अन्यत्र। अन्यत्र। गित्। गित्। आ। आ। ईश दूषणम। ईश दूषणम। ओषणम। ओषणम। आ ईश दूषणम ओषणम। आ ईश दूषणम ओषणम। ओत। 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 ओदन्तो। ओदन्तो। निपातः। निपातः। प्रगृह्यः। प्रगृह्यः। स्यात्। स्यात्। ओदन्तो निपातः प्रगृह्यः स्यात्। ओदन्तो निपातः प्रगृह्यः स्यात्। अहो ईशा। अहो ईशा। सम्बुद्धौ। सम्बुद्धौ। शाकल्यस्ये। शाकल्यस्ये। तावनार्षे। तावनार्षे। सम्बुद्धौ शाकल्यस्ये तावनार्षे। सम्बुद्धौ शाकल्यस्ये तावनार्षे। सम्बुद्धि निमित्तक। सम्बुद्धि निमित्तक। ओकारो। ओकारो। वा। वा। प्रगृह्यो। प्रगृह्यो। वैदिके। वैदिके। इतौ परे। इतौ परे। सम्बुद्धि निमित्तक ओकारो वा प्रगृह्यो वैदिके इतौ परे। सम्बुद्धि निमित्तक ओकारो वा प्रगृह्यो वैदिके इतौ परे। विष्णो इति। विष्णु इति। विष्ण इति। विष्णु इति। विष्णविति। विष्णुविति। मय। मय। उयो। उयो। वो वा। वो वा। मय उयो वो वा। मय उयो वो वा। मयः परस्य। मया परस्य। उयो वो। उयो वो। वाचि। वाचि। मयः परस्य उयो वो वाचि। मया परस्य उयो वो वाचि। किं उक्तं। किं उक्तं। किम् उक्तं। उक्तम? किम् उक्तम्? इको सवर्णे। इको सवर्णे। साकल्यस्य। साकल्यस्य। ह्रस्वश्च। ह्रस्वस्य। इको सवर्णे साकल्यस्य ह्रस्वश्च। इको सवर्णे साकल्यस्य ह्रस्वश्च। पदान्त। पदान्त। इको। इको। ह्रस्व वा। ह्रस्व वा। स्युर। स्युर। सवर्णेचि। सवर्णेचि। पदान्ता इको ह्रस्व वा स्युर सवर्णेचि। पदान्त इको ह्रस्व वा स्युर सवर्णेचि। ह्रस्व विधि। ह्रस्व विधि। सामर्थ्यान्। सामर्थ्यान्। न स्वर संधि। न स्वर संधि। ह्रस्व विधि सामर्थ्यान् न स्वर संधि। ह्रस्व विधि सामर्थ्यान् न स्वर संधि। चक्रि अत्र। चक्रियत्र। चक्र्यत्र। चक्रेत्र। पदान्ता इति किम्? पदान्ता इति किम्? गौर्यौ। गौर्यौ। अचोरहाभ्यां द्वे। अचोरहाभ्यां द्वे। अचोरहाभ्यां द्वे। अचोरहाभ्यां द्वे। अचः पराभ्यां। अचः पराभ्यां। रेफ हकाराभ्यां। रेफकाराभ्यां। परस्य। परस्य। यरो। यरो। द्वे वा स्तः। द्वे वा स्तः। अचः पराभ्यां रेफ हकाराभ्यां परस्य यरो द्वे वा स्तः। अचः पराभ्यां रेफकाराभ्यां परस्य यरो द्वे वा स्तः। गौर्यौ। गौर्यौ। न समासे। न समासे। न समासे। न समासे। वाप्यस्वः। वाप्यस्वः। ऋत्यकः। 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 ऋति परे। ऋति परे। पदान्ता। पदान्ता। अकः। अकः। प्राग्वद्वा। प्राग्वद्वा। ऋति परे पदान्ता अकः प्राग्वद्वा। ऋति परे पदान्ता अकः प्राग्वद्वा। ब्रह्म ऋषि। ब्रह्म ऋषि। ब्रह्मर्षि। ब्रह्मर्षि। पदान्ताः किम्? पदान्ताः किम्? आर्च्छत्। आर्च्छत्। इत्यच् संधि। इत्यच् संधि। इत्यच् संधि। इत्यच् संधि। अथ हल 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 संधि। स्तोः। स्तो। शुना। शुना। श्चुः। श्चु। स्तोः शुना श्चुः। स्तो शुना श्चुः। सकारतवर्गयोः। सकारतवर्गयोः। शकार। सकार। च वर्गाभ्यां। च वर्गाभ्यां। योगे। योगे। शकार। सकार। च वर्गौ। च वर्गौ। स्तः। स्तः। सकारतवर्गयोः शकार च वर्गाभ्यां योगे शकार च वर्गौ स्तः। सकारतवर्गयोः शकार च वर्गाभ्यां योगे सकार च वर्गौ स्तः। रामश्चेते। रामस्येते। रामश्चिनोति। रामश्चिनोति। सच्चित्। सच्चित्। शार्ङ्गिञ्जय। सार्गिण्य। शात्। सात। शात्। सात। शात् परस्य। सात परस्य। तवर्गस्य। तवर्गस्य। च्युत्वं न स्यात्। च्युत्वं न स्यात्। शात् परस्य तवर्गस्य च्युत्वं न स्यात्। सात परस्य तवर्गस्य च्युत्वं न स्यात्। विष्णः। विष्णः। प्रश्नः। प्रश्नः। ष्टुना। ष्टुः। ष्टुना। ष्टुना। ष्टुः। ष्टुः। ष्टुना ष्टुः। ष्टुना ष्टुः। स्तोः। स्तो। ष्टुना। ष्टुना। योगे। योगे। ष्टुः। ष्टुः। स्यात्। स्यात्। स्तोः ष्टुना योगे ष्टुः स्यात्। स्तो ष्टुना योगे ष्टुः स्यात्। रामषष्ठः। रामषष्ठः। रामष्टीकते। रामष्टीकते। पेष्टा। पेष्टा। तट्टीका। तट्टीका। चक्रिण्ढौकसे। चक्रिण्डौकसे। न पदान्ताट्टोरणाम्। न पदान्ताट्टोर्णाम्। न पदान्ताट्टोरणाम्। न पदान्ताट्टोर्णाम्। पदान्ताट्। पदान्ताट्। टवर्गात्। टवर्गात्। परस्यानामः। परस्य नाम। स्तोः। स्तोः। ष्टुर्न स्यात्। ष्टुर्न स्यात्। पदान्ताट्टवर्गात् परस्यानामः स्तोः ष्टुर्न स्यात्। पदान्ताट्टवर्गात् परस्य नाम स्तोः ष्टुर्न स्यात्। षट्सन्तः। षट्सन्तः। षट्ते। षट्ते। पदान्तात् किम्? पदान्तात् किम्? ईट्टे। ईट्टे। टोः किम्? टोः किम्? सर्पिष्टमम्। सर्पिष्टमम्। अनाम। अनाम। नवति। नवति। नगरी। नगरी। णामिति। णामिति। वाच्यम्। वाच्यम्। अनाम नवति नगरी णामिति वाच्यम्। अनाम नवति नगरी णामिति वाच्यम्। शरणाम। शरणाम। शरणवतिः। शरणवति। शरणगर्यः। शरणगर्यः। तोः श्री। तोषि। तोः श्री। तोषि। नष्टुत्वम्। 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 संषष्ठः। संषष्ठः। झलाम। जलाम। जशोन्ते। जसोन्ते। झलाम जशोन्ते। जलाम जसोन्ते। पदान्ते। पदान्ते। झलाम। जलाम। जशः। जसा। स्युः। स्युः। पदान्ते झलाम जशः स्युः। पदान्ते जलाम जसा स्युः। वागीशः। वागीशः। यरो। यरो। नुनासिके। नुनासिके। नुनासिको वा। नुनासिको वा। यरो नुनासिके नुनासिको वा। यरो नुनासिके नुनासिको वा। यरः यरः पदान्तस्य पदान्तस्य नुनासिके नुनासिके परे परे नुनासिको नुनासिको वा स्यात्। वा स्यात्। यरः पदान्तस्यानुनासिके परे नुनासिको वा स्यात्। यरः पदान्तस्य नुनासिके परे नुनासिको वा स्यात्। एतन्मुरारिः। एतद् मुरारिः। एतद्मुरारिः। एतद् मुरारिः। प्रत्यये प्रत्यये भाषायां भाषायां नित्यं। नित्यं। प्रत्यये भाषायां नित्यं। प्रत्यये भाषायां नित्यं। तन्मात्रं तन्मात्रं चिन्मयं। चिन्मयं। तोर्लि। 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 तवर्गस्य तवर्गस्य लकारे परे लकारे परे परसवर्णः। परसवर्णः। तवर्गस्य लकारे परे परसवर्णः। तवर्गस्य लकारे परे परसवर्णः। तल्लयः। तल्लयः। विद्वान् लिखति। विद्वान् लिखति। नस्यानुनासिको लः। नस्यानुनासिको लः। नस्यानुनासिको लः। नस्यानुनासिको लः। उदः उदः स्थास्तम्भोः स्थास्तम्भो पूर्वस्य। पूर्वस्य। उदः स्थास्तम्भोः पूर्वस्य। उदः स्थास्तम्भो पूर्वस्य। उदः उदः परयोः परयोः स्थास्तम्भोः स्थास्तम्भो पूर्वसवर्णः। पूर्वसवर्णः। उदः परयोः स्थास्तम्भोः पूर्वसवर्णः। उदः परयोः स्थास्तम्भो पूर्वसवर्णः। तस्मादित्युत्तरस्य। इत्युत्तरस्य। तस्मादित्युत्तरस्य। तस्मादित्युत्तरस्य। पञ्चमी निर्देशेन। पञ्चमी निर्देशेन। क्रियमाणं कार्यं। क्रियमाणं कार्यं। वर्णान्तरेण। वर्णान्तरेण। व्यवहितस्य। व्यवहितस्य। परस्य ज्ञेयं। परस्य ज्ञेयं। पञ्चमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण व्यवहितस्य परस्य ज्ञेयं। पञ्चमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेण व्यवहितस्य परस्य ज्ञेयम्। आदेह परस्य। आदेह परस्य। आदेह परस्य। आदेह परस्य। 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 यद्विहितं। यद्विहितं। तत्तस्य। तत्तस्य। देर्बोध्यं। देर्बोध्यं। परस्य यद्विहितं तत्तस्यादेर्बोध्यं। परस्य यद्विहितं तत्तस्य देर्बोध्यम्। इति सस्यथः। झरो। झरो। झरि। झरि। सवर्णे। सवर्णे। झरो झरि सवर्णे। झरो झरि सवर्णे। हलः परस्य। हलः परस्य। झरो वा लोपः। झरो वा लोपः। सवर्णे झरि। सवर्णे झरि। हलः परस्य झरो वा लोपः सवर्णे झरि। हलः परस्य झरो वा लोपः सवर्णे झरि। खरि च। खरि च। खरि च। खरि च। खरि झलां। खरि झलां। चरः स्युः। चरः स्युः। खरि झलां चरः स्युः। खरि झलां चरः स्युः। इत्युदो। इत्युदो। दस्य। दस्य। तः। तः। इत्युदो दस्य तः। इत्युदो दस्य तः। उत्थानम्। उत्थानम्। उत्तम्भनम्। उत्तम्भनम्। झयो। जयो। होन्यतरस्याम्। होन्यतरस्याम्। झयो होन्यतरस्याम्। झयो होन्यतरस्याम्। झया। जयः। परस्य। परस्य। हस्य। हस्य। वा। वा। पूर्वसवर्णः। पूर्वसवर्णः। झया परस्य हस्य वा पूर्वसवर्णः। जया परस्य हस्य वा पूर्वसवर्णः। नादस्य। नादस्य। घोषस्य। घोषस्य। संवारस्य। संवारस्य। महाप्राणस्य। महाप्राणस्य। तादृशो। तादृशो। वर्ग चतुर्थः। वर्गचतुर्थः। नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशो वर्ग चतुर्थः। नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशो वर्गचतुर्थः। वाघरिः। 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 षष्ठोटि। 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 झयः परस्य। जयः परस्य। षष्ठो। षष्ठो। वाटि। वाटि। झयः परस्य षष्ठो वाटि। जयः परस्य षष्ठो वाटि। तद् शिव। तद् शिव। इत्यत्र। इत्यत्र। दस्य। दस्य। श्चित्वेन। चित्वेन। जकारे कृते। जकारे। कृते। खरि। खरि। चेति। चेति। जकारस्य। जकारस्य। चकारः। चकारः। तद् शिव इत्यत्र दस्य श्चित्वेन जकारे कृते खरि चेति जकारस्य चकारः। तदशिव इत्यत्र दस्य श्चित्वेन जकारे कृते खरि चेति जकारस्य चकारः। तच्छिवः। शिवः। तच्छिवः। शिवः। छत्व। सत्त्व। ममेति वाच्यम्। ममेति वाच्यम्। छत्व ममेति वाच्यम्। छत्व ममेति वाच्यम्। तच्छ। तच्च। लोकेन। लोके। तच्छ लोकेन। तच्च लोके। मोनुस्वारः। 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 मान्तस्य मान्तस्य पदस्यानुस्वारो स्वारो हलि। हलि। मान्तस्य पदस्यानुस्वारो हलि। मान्तस्य पदस्यानुस्वारो हलि। हरिं वन्दे। हरिं वन्दे। नश्च नश्च पदान्तस्य पदान्तस्य झलि। नश्च पदान्तस्य झलि। नस्य मस्य च पदान्तस्य झल्यनुस्वारः। नस्य मस्य च पदान्तस्य झल्यनुस्वारः। यशांसि आक्रंस्यते झलि किं मन्यते। अनुस्वारस्य यै यै परसवर्णः। परसवर्णः। अनुस्वारस्य यै परसवर्णः। अनुस्वारस्य यै परसवर्णः। स्पष्टं स्पष्टं शान्तः। शान्तः। वापदान्तस्य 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 त्वं करोषि त्वं करोषि त्वं करोषि। मो राजि समः समः क्वौ। मो राजि समः क्वौ। क्विबन्ते राजितौ परे समो मस्य मस्य मा एव स्यात्। मा एव स्यात्। क्विबन्ते राजितौ परे समो मस्य मा एव स्यात्। समो मस्य मा एव स्यात्। सम्राट् सम्राट् हेम परे वा हेम परे वा मपरे हकारे परे मस्य मो वा मपरे हकारे परे मस्य मो वा अपरे हकारे परे मस्य मो वा। किं हुम्लयति किं हमलयति किं हुम्लयति। किं हमलयति। यवल परे यवला वा यवला वा यवल परे यवला वा। यवला वा। किं ह्यः किय किं ह्यः किय किं फलयति किं फलयति किं फलयति। किं फलयति। किं ह्लादयति किं ह्लादयति। न परे नः न परे नः न परे हकारे न परे हकारे मस्य नो वा न परे हकारे मस्य नो वा। न परे हकारे मस्य नो वा। किं हृते किं हृते। आद्यन्तौ आद्यन्तौ टकितौ टकितौ आद्यन्तौ टकितौ टित्कितौ यस्योक्तौ तस्य तस्य क्रमादा क्रमादा त्यन्ता वयवौ वयवौ स्तः। स्तः। टित्कितौ यस्योक्तौ तस्य क्रमादाद्यन्ता वयवौ स्तः। यत्कितौ यस्योक्तौ तस्य क्रमादाद्यन्ता वयवौ स्तः। गणोः कुक्टुक् सरि गणोः कुक्टुक् सरि कुक्टुक्षरि वास्तः चयो द्वितीयाः सरि पौष्कर सादेरिति सादेरिति वाच्यम्। वाच्यम्। चयो द्वितीयाः सरि पौष्कर सादेरिति वाच्यम्। चयो द्वितीया सरि पौष्कर सादेरिति वाच्यम्। प्राङ् षष्ठः प्राङ् षष्ठः प्राङ् षष्ठः प्राङ् षष्ठः प्राङ् षष्ठः प्राङ् षष्ठः सुगणत् षष्ठः सुगलत् षष्ठः सुगणत् षष्ठः सुगलत् षष्ठः सुगण षष्ठः षष्ठः डः से धुट् डासे धुट् डः से धुट् डासे धुट् डात् परस्य डात् परस्य सस्य सस्य धुड्वा धुडवा डात् परस्य सस्य धुड्वा डात् परस्य सस्य धुडवा षट् सन्तः षट् सन्तः षट् सन्तः षट् सन्तः नश्च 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 नान्तात् परस्य नान्तात् परस्य सस्य धुड्वा धुडवा नान्तात् परस्य सस्य धुड्वा नान्तात् परस्य सस्य धुडवा सनत्सः संसः संसः शीतुक् सेतुक् शीतुक् सेतुक् पदान्तस्य पदान्तस्य नस्य नस्य शे परे परे तुग्वा तुग्वा पदान्तस्य नस्य शे परे तुग्वा तुग्वा शैशम्भु संचम्भु शैशम्भु संचम्भु शैशम्भु संचम्भु शैशम्भु संचम्भु गमो गमो ह्रस्वादचि ह्रस्वादचि गमुड गमुड नित्यम गमो ह्रस्वादचि गमुड नित्यम गमो ह्रस्वादचि गमुड नित्यम ह्रस्वात् परो ह्रस्वात् परो योगम योगम तदन्तं तदन्तं यत्पदं यत्पदं तस्मात् तस्मात् परस्याचो परस्याचो गमुट् ह्रस्वात् परो योगम तदन्तं यत्पदं तस्मात् परस्याचो गमुट् परो योगम तदन्तं तस्मात् परस्याचो गमुट्। प्रत्यङ्गात्मा सुगर्णीशः सन्नच्युतः समः सुटि समः सुटि समोरुः सुटि समोरुः सुटि अत्रानुनासिकः पूर्वस्य तु वा अत्रानुनासिकः पूर्वस्य तु वा अत्र रुप्रकरणे रोः पूर्वस्यानुनासिको वा अत्र रुप्रकरणे रोः पूर्वस्यानुनासिको वा अनुनासिकात् परोनुस्वारः अनुनासिकात् परोनुस्वारः अनुनासिकं विहाय रोः पूर्वस्मात् परो नुस्वारागमः अनुनासिकं विहाय रोः पूर्वस्मात् परोनुस्वारागमः खरवसानयोर् विसर्जनीयः खरवसानयोर्विसर्जनीयः खरि अवसाने च पदान्तस्य रेफस्य विसर्गः खरि अवसाने च पदान्तस्य रेफस्य विसर्गः सम्पुङ्कानां सो वक्तव्यः सम्पुङ्कानां सो वक्तव्यः संस्कर्ता संस्कर्ता पुमः खय्यं परे पुमः खय्यं परे अम्परे खै पुमोरुः अम्परे खै पुमोरुः पुंस्कोकिलः पुंस्कोकिलः नश्छव्य प्रशांत नश्छव्य प्रशांत अम्परे छवि नान्तस्य पदस्य रुः अम्परे छवि नान्तस्य पदस्य रुः न तु प्रशांत शब्दस्य न तु प्रशांत शब्दस्य विसर्जनीयस्य सः विसर्जनीयस्य सः खरि खरि चक्रिंस्त्रायस्व चक्रिंस्त्रायस्व अप्रशान् किं प्रशान्तनोति पदस्येति किं हन्ति नृन् पे नृन् पे नृनित्यस्य रुरुवापे नृनित्यस्य रुरुवापे कुप्वोः अहका अहपौ च कुप्वोः अहका अहपौ च कवर्गे पवर्गे च विसर्गस्य अहका अहपौ स्तः चाद् विसर्गः कवर्गे पवर्गे च विसर्गस्य अहका अहपौ स्तः चाद् विसर्गः कवर्गे पवर्गे च विसर्गस्य अहका अहपौ स्तः चाद् विसर्गः नृम अह पाहि नृम अह पाहि नृह पाहि नृह पाहि नृम अह पाहि नृमः पाहि नृन् पाहि तस्य परमाम्रेडितम् तस्य परमाम्रेडितम् द्विरुक्तस्य परमाम्रेडितम् स्यात् द्विरुक्तस्य परमाम्रेडितम् स्यात् कानाम्रेडिते कानाम्रेडिते कान्नकारस्य रुः स्यादाम्रेडिते कान्नकारस्य रुः स्यादाम्रेडिते कांस्कान् कांस्कान् छे च ह्रस्वस्य छेतुक् ह्रस्वस्य छेतुक् शिवच्छाया पदान्ताद्वा। पदान्ताद्वा पदान्ताद्वा दीर्घात् पदान्ताच्छे तुग्वा दीर्घात् पदान्ताच्छे तुग्वा लक्ष्मी छाया लक्ष्मीच्छाया लक्ष्मी छाया लक्ष्मी छाया इति हल संधि। अथ विसर्ग संधि। अथ विसर्ग सन्धिः। अथ विसर्ग संधि। अथ विसर्ग सन्धिः। विसर्जनीयस्य सः। विसर्जनीयश्च। विसर्जनीयस्य सः। विसर्जनीयश्च सः। खरि खरि। विष्णुस्त्राता विष्णुत्राता। वासरि वासरि। वासरि वासरि। शरि सरि। विसर्गस्य विसर्गस्य। विसर्गो वा विसर्गो वा। शरि विसर्गस्य विसर्गो वा। सरि विसर्गस्य विसर्गो वा। हरिषेते हरिः चेते। हरिष्येते हरिष्येते। ससजुषोरुः सदजुचोरुः। ससजुषोरुः सदजुचोरुः। पदान्तस्य पदान्तस्य। सस्य तस्य। सजुषश्च सदुषश्च। रुः स्यात्। रुः स्यात्। पदान्तस्य सस्य सजुषश्च रुः स्यात्। पदान्तस्य तस्य तदुषश्च रुः स्यात्। अतो अतो। रोर रोर्। प्लुतादप्लुते। प्लुतादप्लुते। अतो रोर प्लुतादप्लुते। अतो रोर्प्लुतादप्लुते। अप्लुतादतः। प्लुतादतः। परस्य। परस्य। रोरुः। रोरुः। स्यादप्लुतेति। प्लुतेति। अप्लुतादतः परस्य रोरुः स्यादप्लुतेति। अप्लातः परस्य रोरुः स्यादप्लुतेति। शिवोर्च्यः। शिवोर्च्यः। हसि च। खर्च। तथा। तथा। शिवो वन्द्यः। शिवो वन्द्यः। भो। भो। भगो। भगो। अघो। अघो। अपूर्वस्य। अपूर्वस्य। योषि। योषि। भो भगो अघो अपूर्वस्य योषि। भो भगो अघो अपूर्वस्य योषि। एतत् पूर्वस्य। एतत् पूर्वस्य। रोर्यादेशोषि। रोर्यादेशोऽसि। एतत् पूर्वस्य रोर्यादेशोषि। एतत् पूर्वस्य रोर्यादेशोऽसि। देवा इहि। देवा इहि। देवा इहि। देवा इहि। भोस्। भोस्। भगोस्। भगोस्। अघोस्। अघोस्। इति। इति। सान्तानिपाताः। शान्तानिपाताः। भोस् भगोस् अघोस् इति सान्तानिपाताः। भोस् भगोस् अघोस् इति शान्तानिपाताः। तेषां। तेषां। रोर्यत्वे। रोर्यत्वे। कृते। कृते। तेषां रोर्यत्वे कृते। तेषां रोर्यत्वे कृते। हलि सर्वेषां। हलि सर्वेषां। हलि सर्वेषां। हलि सर्वेषां। भो। भो। भगो। भगो। अघो। अघो। अपूर्वस्य। अपूर्वस्य। यस्य लोपः। यस्य लोपः। स्याद्धलि। स्याद्धलि। भो भगो अघो अपूर्वस्य यस्य लोपः स्याद्धलि। भो भगो गो पूर्वस्य यस्य लोपः स्याद्धलि। भो देवाः। भो देवा। भगो नमस्ते। भगो नमस्ते। अघो याहि। अघो याहि। रो सुपि। रो सुपि। रो सुपि। रो सुपि। अहनो। आनो। रेफादेशो। रेफादेशो। नत सुपि। न तो सुपि। अहनो रेफादेशो नत सुपि। आनो रेफादेशो न तो सुपि। अहरहः। अहरः। अहर्गणः। अहर्गणः। रोरि। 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 रेफस्य। रेफस्य। रेफे परे। रेफे परे। लोपः। लोपः। रेफस्य रेफे परे लोपः। रेफस्य रेफे परे लोपः। ढ्रलोपे। ढ्रलोपे। पूर्वस्य। पूर्वस्य। दीर्घोणः। दीर्घोणः। ढ्रलोपे पूर्वस्य दीर्घोणः। ढ्रलोपे पूर्वस्य दीर्घोणः। ढ्ररेफयोर्। ढ्रेफयोर्। लोप। लोप। निमित्तयोः। निमित्तयोः। पूर्वस्याणो। पूर्वस्याणो। दीर्घः। दीर्घः। ढरेफयोर्लोपनिमित्तयोः पूर्वस्याणो दीर्घः। ढरेफयोर् लोपनिमित्तयोः पूर्वस्याणो दीर्घः। पुनारमते। पुनारमते। हरिरम्यः। हरिरम्यः। शम्भुराजते। शम्भुराजते। अणः किम्। अणः किम्। दृढः। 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 मनस्रथ। मनस्रथ। इत्यत्र। इत्यत्र। ऋत्वे। ऋत्वे। कृते। कृते। हसि। हसि। चेत्युत्वे। चेत्युत्वे। रोरीति। रोरीति। लोपे। लोपे। च प्राप्ते। च प्राप्ते। मनस्रथ इत्यत्र ऋत्वे कृते हसि चेत्युत्वे रोरीति लोपे च प्राप्ते। मनस्रथ इत्यत्र ऋत्वे कृते हसि चेत्युत्वे रोरीति लोपे च प्राप्ते। विप्रतिषेधे परं कार्यम्। विप्रतिषेधे परं कार्यम्। विप्रतिषेधे परं कार्यम्। विप्रतिषेधे परं कार्यम्। तुल्य बल विरोधे। तुल्य बल विरोधे। परम कार्यं स्यात्। परम कार्यं स्यात्। तुल्य बल विरोधे परम कार्यं स्यात्। तुल्य बल विरोधे परम कार्यं स्यात्। इति लोपे प्राप्ते। इति लोपे प्राप्ते। पूर्वत्र। पूर्वत्र। सिद्धमिति। सिद्धमिति। रोरी। रोरी। इत्यस्य। यस्य। सिद्धत्वा। सिद्धत्वा। दुत्वमेव। दुत्वमेव। पूर्वत्र सिद्धमिति रोरीत्यस्य सिद्धत्वा दुत्वमेव। पूर्वत्र सिद्धमिति रोरित्यस्य सिद्धत्वा दुत्वमेव। मनोरथः। मनोरथः। एतत्तदोः। एतत्तदो। सुलोपो। सुलोपो। कोरनै। समासे। समासे। हलि। हलि। एतत्तदोः सुलोपो कोरनै समासे हलि। एतत्तदो सुलोपो कोरनै समासे हलि। अककार। अककार। योरे। योरे। तत्तदोर्यः। तत्तदोर्यः। सुस्तस्य। सुस्तस्य। लोपो। लोपो। हलि। हलि। न तु। न तु। नै समासे। नै समासे। अककार योरे तत्तदोर्यः सुस्तस्य लोपो हलि न तु नै समासे। अककार योरे तत्तदोर्यः सुस्तस्य लोपो हलि न तु समासे। एष विष्णुः। एष विष्णुः। स शम्भुः। स शम्भुः। अकोः किम्। अकोः किम्। एष को रुद्रः। एष को रुद्रः। अनै समासे किम्। अनै समासे किम्। असः शिवः। असः शिवः। हलि किम्। हले किम्। एषोऽत्र। एषोऽत्र। सोचि। सोचि। लोपे। लोपे। चेत्पादपूर्णम्। चेत्पादपूर्णम्। सोचि लोपे चेत्पादपूर्णम्। सोचि लोपे चेत्पादपूर्णम्। स इत्यस्य। स इत्यस्य। सोर्लोपः। सोर्लोपः। स्यादचि। स्यादचि। पादश्चेल्लोपे। पादश्चेल्लोपे। सत्येव। सत्येव। पूर्येत। पूर्येत। स इत्यस्य सोर्लोपः स्यादचि पादश्चेल्लोपे सत्येव पूर्येत। स इत्यस्य सोर्लोपः स्यादचि पादश्चेल्लोपे सत्येव पूर्येत। सेमामविद्धि। सेमामविद्धि। प्रभृतिम्। प्रभृतिम्। सेमामविद्धि प्रभृतिम्। सेमामविद्धि प्रभृतिम्। सैष दाशरथी रामः। सैष दाशरथी रामः। इति विसर्गसन्धिः। इति विसर्गसन्धिः। इति पञ्चसन्धि प्रकरणम्। इति पञ्चसन्धि प्रकरणम्। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः।